भाट्टरहस्ये कर्मत्व विचार प्रकरणे कश्चन अंशः वक्तव्य इति आदिष्टोऽहम्। द्वितीयार्थ विचारः भाट्टरहस्ये महान् अस्ति। मन्ये एकवारं स्तोकं पचति मृदु पचति इत्यत्र विवरणं मया व्यधायि, अतः इदानीं परिमिते समये यथाशक्ति घटं जानाति इत्यत्र वाक्यार्थः उच्यते। अत्रायम् आरम्भः क्रियाजन्य फलशालित्वं कर्मत्वं, क्रियाजन्य फलशालित्वम् इति कथनकाले क्रियायां परसमवेतत्वं निवेशनीयं, परसमवेत क्रियाजन्य फलशालित्वं कर्मत्वम् इति लभ्यते। ग्रामं गच्छति इत्यत्र परसमवेता, पर नाम स्वभिन्न, ग्रामभिन्न समवेता या क्रिया गमनक्रिया तज्जन्य फलाश्रयत्वं ग्रामे वर्तते। ग्रामभिन्नः चैत्रः, तत्समवेता क्रिया गमनक्रिया तज्जन्य फलशालित्वं ग्रामे वर्तते इति समन्वयः तत्र इष्टः। तत्र नैयायिकमते बहवः अंशाः निरूपिताः, एतैः अनूदिताः। परसमवेतत्वं कथं निर्वचनीयं, परशब्दस्य स्वभिन्नेत्यर्थः, भेदस्य कथं भानम् इत्यादिकं तत्र ग्रामत्वावच्छिन्न प्रतियोगिताकभेदः अत्र विवक्षितो वा, तद्व्यक्तिभेदः विवक्षितो वा इत्यादिकं विचार्य तत्र एकः निर्णयः नैयायिकैः कृतः इति उक्तम् अस्ति। परन्तु तथा व्युत्पत्तिवादे नास्ति, तत् प्राक्तनग्रन्थे स्यात्। यतः तद्व्यक्तित्वेन रूपेण प्रतियोगी भासते इत्युक्तमस्ति। अतः चैत्रः चैत्रं गच्छति इत्यादौ अनुपत्तिः नास्ति इत्यादिकम् उक्तमस्ति। मम विषयः कः इति चेत् घटं जानाति इत्यत्र कथं बोधः, परसमवेत क्रियाजन्य फलशालित्वं कर्मत्वम् इत्युक्तौ द्वितीयायाः कर्मत्वम् अर्थः घटं जानाति तत्र न हि घटे ज्ञानजन्य फलाश्रयत्वं वर्तते। ज्ञानजन्य फलाश्रयत्वं वैयाकरणैः स्वीक्रियेत, परन्तु भाट्टरहस्ये तु ज्ञानजन्य फलाश्रयत्वं नास्ति। अतः तत्र विषयत्वमेव कर्मत्वं, चैत्रनिष्ठं चैत्रकर्तृकम् अथवा सामान्यतः चैत्रीयं घटकर्मकं घटविषयक ज्ञानाश्रयत्वं, चैत्रीयं घटविषयक ज्ञानाश्रयत्वम् इति बोधः तत्र वर्णितः। इदं तावत् नैयायिकमतखण्डनानन्तरं विद्यमानं वर्तते। विद्यमाना पंक्तिः। स्वमते तावत् परसमवेत क्रियाजन्य फलशालित्व समनयतः कश्चन अखण्डोपाधिः स्वीक्रियते इति तु अनन्तरं वक्ष्यते। इदानीं विषयत्वं कर्मत्वम् इति स्थितम्। अत्र मया विवक्षितः अंशः यथा ग्रन्थमया अनूद्यते। कात्यायनवार्तिकम् आश्रित्य अत्र प्रश्नः क्रियते। सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इत्यस्ति। अत्र वा इत्यत्र कश्चन विशेषः वर्तते, अतः वा इति। सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङाम्, अस्य अर्थः सुपां
कारकाणि अर्थाः भवन्ति। संख्या चैव तथा तिङाम्, तिङामपि कारकम् अर्थः वर्तते, परन्तु संख्या च उभयत्र अर्थः। द्वेकयोर्द्विवचने एकवचने बहुषु बहुवचनम् इति सूत्रद्वयेन एकवाक्यत्वं स्वीक्रियते लक्कर्मणि इति सूत्रस्य। तथा च किं भवति, बहुषु बहुवचनं, बहुत्वे अर्थे बहुवचनं, द्वित्वैकैत्वयोः एते स्तः इति कौमुदी, द्वित्वे द्विवचनं, बहुत्वे बहुवचनम् इति तत्र वर्तते। तत्र प्रसिद्धो नियमः, तत्र नियमः प्रकृतेषु च यथा समयं मया वक्तुं प्रयत्नः क्रियते, यतः किमर्थमिति चेत् प्रसिद्धो नियमस्तत्र इत्यस्ति। नियमः द्विविधः भवति, प्रत्ययनियमः, अर्थनियमः, प्रत्ययनियमश्च। प्रसिद्धो नियमः इत्यत्र अर्थनियमः उच्यते। नियमः प्रकृतेषु वा इत्यत्र प्रत्ययनियमः उच्यते। वा इति शब्देन एके नियमे स्वीकृते सति अन्यो नियमः नास्ति इति लभ्यते। तत् कथमिति वदामि। प्रथमतः अर्थनियमो नाम कः, प्रत्ययनियमो नाम कः इति उच्यते। अर्थनियमो नाम तत्र कस्मिंश्चित् अर्थे कश्चन प्रत्ययः भवति, तत्र अर्थे नियमः क्रियते। कर्मण्येव द्वितीया, कर्मण्येव द्वितीया, क्षन्तव्यं भवता एवं कृतमस्ति मया तदेव। कर्मणि द्वितीयैव अस्माभिः एवं भाति, तथा नास्ति। अस्माभिः पाठकाले पुनः पुनः उच्यते एवकारः भिन्नस्थले योजनीयः इत्येव अस्माभिः पाठितं, समीचीनं। तत्र कर्मणि द्वितीयैव अर्थनियमः, अर्थनियमः तत्र प्रथमतः अर्थनियमः उक्तः। कर्मणि द्वितीयैव, एकत्वे एकवचनमेव, बहुत्वे बहुवचनमेव इति वदामि। सत्यं वदामि। नियम्य, तत्र नियमः अर्थनियमः इत्यस्ति किल, तत्र उक्तमस्ति अर्थविषयकः अयं नियमः। कर्मणि द्वितीयैव इत्यत्र तम् अर्थम् आदाय अयं नियमः क्रियते। अत्र मीमांसकमते यथा अयोगव्यवच्छेदः नियमः इति तथा एतेषां मते नास्ति। नियमो नाम परिसंख्या, परिसंख्या नियमपरिसंख्ययोः भेदः नास्ति। अत्र अर्थनियमः नाम अयं कर्मणि द्वितीयैव, प्रत्ययनियमो नाम कर्मण्येव द्वितीया इति। एवं स्थिते विषयित्वं विषयत्वं वा द्वितीयार्थः इत्युच्यते किल, तत् कथं सङ्गच्छति। द्वितीयायाः विषयत्वं तु नार्थः, कर्मण्येव द्वितीया, कर्मणि द्वितीयैव अर्थनियमः, प्रथमतः अर्थनियमः स्वीक्रियताम्। कर्मणि द्वितीयैव, तर्हि कर्मार्थे द्वितीयैव भवति, अन्यत् न भवति, अन्यत् पदं न भवति। तेन कथम् इदं वार्यते इति चेत् विषयत्वं विषयत्वार्थकत्वं कथं वार्यते चेत् आपाततः प्रश्नः। कर्मणि द्वितीयैव इत्युक्तौ, कर्मणि द्वितीयैव इत्युक्तौ कर्मणि द्वितीया भवति, कर्मणि द्वितीयैव भवति, अन्योर्थः भवितुमर्हति। कर्मणि द्वितीयैव भवति इति किल अर्थः भवति इति चेत् सत्यं, तथापि मन्यते सः कर्मणि द्वितीयैव इति कथनकाले अन्योर्थः न भवति इति कृत्वा पृच्छति कथं लक्षणा कृता इति। अनन्तरं प्रत्ययनियमः कर्मण्येव द्वितीया,
कर्मण्येव द्वितीयः एवं करणे एव तृतीयः इति अस्ति। एतद् नियमद्वयं किमर्थं स्वीकर्तव्यम् इति चेत् एतन् नियमद्वयं यदि न स्वीक्रियते तदा छन्दसि सुपां सुपो भवन्ति इति व्यत्यय अनुशासनं वर्तते। इदम् अनुशासनं लक्षणायाः प्रतिप्रसवः। सामान्यतः विभक्तेः विभक्त्यन्तरार्थे लक्षणा नास्ति। अनन्तरं वयं वदामः विभक्तेः स्वार्थभिन्नार्थे लक्षणा नास्ति इत्यपि परिष्कारः वर्तते। प्रथमतः विभक्तेः विभक्त्यन्तरार्थे लक्षणा नास्ति, विभक्तेः अन्यार्थे लक्षणा नास्ति इति प्रतिषेधः वर्तते। अस्मिन् प्रतिषेधे सति छन्दसि सुपां सुपो भवन्ति इति अनुशासनं इदम् अनुशासनं व्यत्यय अनुशासनम् इत्युच्यते। अनेन अनुशासनेन किम् उच्यते इति चेत् धुरि दक्षिणायाः इति प्रयोगः, वैदिकप्रयोगः। तत्र दक्षिणायाम् इति सप्तम्यर्थे दक्षिणायाः इति प्रयुक्तम्। एवमेव ऋजवः सन्तु पन्थाः, ऋजवः सन्तु पन्थाः इति पन्थानः इति प्रयोक्तव्ये। एतादृशप्रयोगाः सन्ति। अयं प्रतिप्रसवः तदानीमेव सङ्गच्छते यदि लक्षणा न स्यात्। यदि लक्षणा स्वीक्रियते तर्हि निषेधः कः, तस्य तदनन्तरं सम्भवत्प्राप्तिकस्य पुनः विधानं प्रतिप्रसवः। अयं प्रतिप्रसवः कथं किं भवति? प्रतिप्रसवलक्षणम् अपवादः प्रतिप्रसवः सुलभतया निषेधस्य निषेधः प्रतिप्रसवः इति खण्डदेवाचार्येण अन्यद् उक्तं झटिति न स्मर्यते। पूषा प्रपिष्ठभागः इत्यत्र शास्त्रान्तरेण प्राप्तप्रतिषेधस्य सम्भवत्प्राप्तिकस्य पुनर्विधानम् इति अस्ति। अत्र पश्यतु किमुक्तं, प्रतिप्रसवः अत्र भवति। अयं प्रतिप्रसवः व्यर्थः, लक्षण एव क्रियताम्। कर्तृकर्मणोः कृति इति सूत्रमस्ति। ल्यब् लोपे कर्मण्यधिकरणे च इति सूत्रमस्ति। कर्तृकर्मणोः कृति इति प्रसिद्धं, जगतः कर्ता कृष्णः इति उदाहरणं। ल्यब् लोपे कर्मण्यधिकरणे च इति प्रासादम् आरुह्य प्रेक्षते, प्रासादात् प्रेक्षते। तादृशस्थले कर्मत्वे लक्षणा उच्यते। जगतः कर्ता कृष्णः, तत्र षष्ठ्याः कर्मत्वे लक्षणा इति मतं नैयायिकैरपि स्वीक्रियते। तत्र लक्षणा स्वीकारः क्रियते चेत् तर्हि लक्षणा किमर्थं? लक्षणार्थम् अनुशासनं किमर्थं? यदि लक्षण तदेव कर्मत्वे लक्षणा नहीं तथा नास्ति। जगतः कर्ता कृष्णः इत्यत्र षष्ठी भवति किल, षष्ठी जातः कर्तृकर्मणो कृद्योगे षष्ठी विधीयते। सम्बन्धसामान्ये षष्ठी शेषे इत्यनेन विहिता वर्तते। तथा सति इति सूत्रारम्भः किमर्थः? मम संशयः, इयं षष्ठी कर्मण्येव विहिता किल, इयं षष्ठी तादृशषष्ठ्यपेक्षया भिन्ना किल। तदेव उच्यते मया। तर्हि शक्तिरेव भवति किल इति संशयो जायते। न तथा नास्ति। शक्तिस्तु सम्बन्धत्वेन रूपेण सम्बन्धे शक्तिः, कर्मत्वेन रूपेण इति एकः पक्षः, सम्बन्धत्वेन रूपेण कर्मत्वे लक्षणा इति स्वीकृत्य उच्यते। अन्यथा तावत् कर्तृकर्मणोः कृति इति सूत्रं यदि लक्षणां न प्रतिपादयति तर्हि तत्प्रयुक्तकार्याणि वक्तव्यानि किल। सम्बन्धसामान्ये ये षष्ठी भवति तत्प्रयुक्तकार्याणि भवन्ति वा? अत्र कर्तृकर्मणोः कृद्योगे षष्ठी न समस्यते
इत्युच्यते। कृत्योगे षष्ठी न समस्यते इत्यस्ति। यदि तत्र शक्तिरस्ति चेत् तत्र समासनिषेधः। अनन्तरं प्रतिप्रसवः अपि वर्तते। किम् उच्यते तत्र कृत्योगेन तत्र प्रतिपदविधाना षष्ठी न समस्यते तदेव उच्यते भो। प्रतिपदविधाना षष्ठी न समस्यते कृत्योगात् षष्ठी समस्यते इति प्रतिप्रसवः। एतत् सर्वं तत्र चिन्तनीयमिति तद्विषये मया ततोऽधिकं नोच्यते न ज्ञायते मया। यः अंशः मया ज्ञायते स एव वक्तव्यः। तत्र कर्मत्वे लक्षणा स्वीकृता इति मन्महे। ग्रन्थे तु अस्ति, व्युत्पत्तिवादकारो तथैव स्वीकरोति। कर्मत्वे लक्षणा स्वीकृता चेत् निरूढलक्षणं भवतु। एवं स्यात्। तत्र कर्मत्वे लक्षणा किमर्थं वक्तव्या? कर्मत्वे लक्षणा किमर्थं वक्तव्या? लक्षणा मास्तु। ते अनेनैव अनुशासनेन ज्ञायते। तत्र अयं नियमः वर्तते, अर्थनियमः प्रत्ययनियमः, अर्थनियमः प्रत्ययनियमश्च वर्तते इति। अत्र समाधानम् उच्यते नियमद्वयम्, अर्थनियमः प्रत्ययनियमः इति। अर्थनियमस्य विषये मया समाधानं पूर्वमेव उक्तम्। अर्थनियमः कः? कर्मणि द्वितीयैव इति अर्थनियमः। कर्मणि द्वितीयैव इति कथनेन विषयत्वार्थकत्वं कथं प्रतिषिद्धं भवति? कर्मणि द्वितीयैव भवति, अन्या विभक्तिः न भवति। अन्या विभक्तिः न भवति इत्येव उच्यते तत्र। तत्र प्रश्न सजातीय शब्दान्तरम् अत्र निषिध्यते। भाष्यकारेण एवम् उक्तमस्ति, तुल्यपदानि हि निषिध्यन्ते इति भाष्यं नाम प्रकृते महाभाष्यम्। अनन्तरं तत्र द्वैतयोर्द्विवचनैकवचने इत्यत्र बहुषु बहुवचनम् इत्यत्रापि द्वित्वे बहुत्वे एकत्वे च द्विवचन एकवचने भवतः अनेन बहुवचनं हि निषिध्यते इत्युक्तम्। तेन किं ज्ञायते? सजातीयनिषेधपरत्वमेव ज्ञायते। अपि च अत्र कश्चन प्रश्नः, भवता प्रकृते किम् उक्त्वा आगतं? कर्मणि द्वितीयैव इति उक्तमस्ति। अयं कः नियमः? अर्थनियमः। कर्मणि द्वितीयैव इति नियमः। अत्र शब्दनियमोऽपि अन्तर्गतः। शब्दनियमसंवलितः अयम् अर्थनियमः। तेन किं ज्ञायते? कर्मणि द्वितीयैव, द्वितीया कर्मण्येव। तत्तु भाष्यकारेष्टं न, यतः वा इत्युक्तम्। नियमः प्रकृतेषु वा इति वार्तिकमस्ति। तेन किं भवति? शब्दनियमः यत्र भवति तत्र अर्थनियमः यत्र भवति तत्र शब्दनियमः नास्ति। तत्र वदति, यदि अयं नियमः स्वीक्रियते अव्ययं भवति, अव्ययात् सुबुत्पत्तिः स्वीक्रियते। अव्ययस्य प्रातिपदिकसंज्ञा क्रियते, सुबुत्पत्तिः स्वीक्रियते। तत्र सुपः संख्यानार्थः। कुतो नार्थः? अव्ययं निस्संख्यमिति प्रयोगः क्रियते। निस्संख्यं नाम संख्याविशिष्टार्थकं न। यदि भवान् अर्थनियमस्थले शब्दनियमोऽपि आनयति तर्हि तत्र अर्थः एव नास्ति। अव्ययस्थले सुपु भवति। सुपः कः अर्थः? एकत्वम् अर्थः इति मन्यते, अथवा द्वित्वम् अर्थः, बहुत्वम् अर्थः। अर्थः एव नास्ति। एकत्वे एव एकवचनम् इति प्रत्ययनियमः तत्र कथं सङ्गच्छते? अनेन ज्ञायते अर्थनियमः यत्र उच्यते तत्र प्रत्ययनियमस्य प्रसक्तिः नास्ति।
अर्थनियमः अन्यः अतः वाकारः तत्र प्रयुक्तः आचार्येण अत्र कश्चन विशेषः सुपां सुपो भवन्ति इत्यत्र सुपां सुपो भवन्ति इत्यत्र सुपां सुपो भवन्ति इत्यत्र शौचसमुच्चष्टाभ्यां स्नेभ्यां सर्वे भवन्ति इति नार्थः सुः भवति इत्येव अर्थः इति व्याख्यानं कृतं सुः भवति इत्येव अर्थः धुरिदक्षिणायाः इत्यत्र सुः भवति वा कुत इत्युक्तौ शौचसमुच्चष्टाभ्यां स्नेभ्यां नसोसां ङी भवति तत्र सप्तम्यर्थे भवति अतः तत्र किं भवति छन्दसि सुपां सुपो भवन्ति इत्यत्र सप्तम्यर्थे षष्ठी भवति किल सुपो भवन्ति इत्यस्य सर्वाः विभक्तयः भवन्ति इति अर्थवर्णनं कुतः न क्रियते इति चेत् तत्र तावत् व्यत्यय अनुशासन बलेनैव सप्तम्यर्थे षष्ठी भवति सुप तदर्थं सर्वाः विभक्तयः सुप् शब्देन स्वीकर्तव्याः न इति तद्व्याख्यानं मया दृष्टमस्ति इदं किमर्थं मया प्रकृते उक्तं चेत् अव्ययादात् सुपः इत्यत्र सर्वे सुपः भवन्ति इति नार्थः तत्र प्रातिपदिकम् अस्ति अर्थवदधातुरप्रत्ययः प्रातिपदिकं या प्रातिपदिकात् अनन्तरं किं भवति विभक्तिः सूत्रं किल विभक्तिश्च इति सूत्रं मम तमिळ्भाषायां कवल इत्युच्यते किल ते विभक्त्यन्ताः पदम् इति तत् आगच्छति विभक्तिश्च इति सुप्तिगौ विभक्तिसंज्ञौ स्तः किल वृत्तिः तत्र किं भवति विभक्त्यन्त तत्र प्रातिपदिकसंज्ञायां कृतायां सुविभक्तिरागच्छति तदर्थं सुरेव आगच्छति सर्वाः विभक्तयः नागच्छन्ति इति एकः पक्षः मया अन्योपि पक्षः श्रुतः सर्वाः विभक्तयः तत्र भवन्ति इति पक्षः अस्ति वा सर्वासां विभक्तीनाम् एकवचनानि भवन्ति अस्तु अत्र अव्ययादात् सुपः इत्यत्र वस्तुतः सर्वाः विभक्तयः न भवन्ति एकवचनानि भवन्ति इति यथेन उक्तं प्रकृतमनुसरामः अर्थनियमः सरि शब्दनियमः स्वीक्रियते शब्दनियमः कः इति चेत् तस्मिन्नेव अर्थे भवति यस्मात् शास्त्रात् अयम् अर्थः ज्ञातः तत्र नियमः इति पंक्तिरस्ति यस्मात् शास्त्रात् कर्मणि द्वितीया इति शास्त्रात् अयम् अर्थः ज्ञातः तत्र तत्शास्त्र विषये इत्यर्थः तत्र नाम तत्शास्त्रे इति न तस्मिन् शास्त्रे अयं नियमः इति तु अनन्वितं भवति प्रत्यये एव अयं नियमः तच्छास्त्र संबन्धितया तच्छास्त्रस्थले कर्मणि द्वितीया इति शास्त्रस्थले अयं नियमः उच्यते इति तत्रापि दोषः नास्ति सजातीय निषेधः एव क्रियते सजातीय विभक्त्यन्तरमेव तत्र निषिध्यते कर्मण्येव द्वितीया कर्मणि द्वितीयैव किल कर्मणि द्वितीयैव कर्मण्येव द्वितीया इत्युक्तौ इयं द्वितीया कर्मण्येव भवति अन्यार्थे न भवति इयं द्वितीया सत्यम् इयं द्वितीया कर्मण्येव भवति इत्युक्तौ कर्मण्येव भवति अन्यार्थे न भवति इत्युक्तौ अन्यार्थे कस्मिन् अर्थे सजातीयार्थे न भवति कारणत्वादो न भवति विषयत्वे तु भवितुमर्हति इति अत्र पूर्वं किं पृष्टं सुपां सुपो भवन्ति इति व्यत्यय अनुशासनस्य का गतिः षष्ठी विधायक कर्तृकर्मणोक्ति इत्यादि अनुशासनस्य का गतिः इति चेत् तद् सुलभतया उच्यते
व्यत्यय अनुशासनं तावत् छन्दसि भवति, छन्दसि भवति। तत्र प्रतिप्रसवः सङ्गच्छति। कथम् इति चेत् सजातीय निषेधे सति प्रतिप्रसवः तत्र क्रियते छन्दसि। षष्ठी भवति कर्तृकर्मणोः कृति इति षष्ठी विधानं किमर्थम् इति चेत् लोकवेदसाधारण्येन तत्र धुरि दक्षिणायाः इत्यत्र वेदे लक्षणा तु नास्ति, लोके लक्षणा नास्ति। धुरि दक्षिणायाः इत्यत्र सजातीये सप्तम्यर्थे लक्षणा न कर्तव्या लोकरीत्या। तत्र प्रतिप्रसवः क्रियते, वेदे तु कर्तुं शक्यते इति। अत्र कर्तृकर्मणोः कृति इत्यत्र का गतिः इति चेत् लोकवेदसाधारण्येन इदम् अनुशासनं प्रवर्तते, कर्मत्वे लाक्षणिकमिदम् अनुशासनं प्रवर्तते इति। एवं चेत् तत्र प्रश्नः, पादामे सुकुमाराः, पादामे सुकुमाराः अक्षीणि मे प्रदर्शनीयानि, अक्षीणि मे प्रदर्शनीयानि इति प्रयोगः, भाष्यप्रयोगः कथं सङ्गच्छति। तत्र तु भवता किम् उक्तमस्ति, सजातीयार्थः न भवति, विजातीयार्थः विषयत्वं लाक्षणिकं भवितुमर्हति इति भवद्भिः उक्तं। सजातीयार्थः बहुत्वं कथं भवति अत्र? वस्तुतः इदम् अनन्वितं वर्तते। अक्षीणि मे प्रदर्शनीयानि इत्युक्तौ अक्षिद्वयमेव वर्तते, अयं तु न त्रिनेत्रः, तत्र अक्षीणि मे प्रदर्शनीयानि इति कथं सङ्गच्छति इति चेत् तत्र उक्तमस्ति, जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इति सूत्रं। बहुवचनम् इत्येव अस्ति। जात्याख्यायां बहुवचनम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इत्यर्थे। अहं सूत्रार्थं वर्णयामि, तत्र भवन्तः पश्यन्तु। अत्र तु जात्याख्यायां, जातिः आख्या शब्दस्य अभिधेया इत्यर्थः। जातौ अभिधेयायां किं भवति, एकवचनं भवति। एकस्मिन् बहुवचनं भवति अन्यतरस्याम्। इदं तत्र तु कदाचित् एकवचनं भवति। जात्याख्यायां बहुवचनस्यैकवचनम् अन्यतरस्याम् इति आचार्यः, अहं सूत्रार्थं वर्णयामि, तदानीं भवन्तः स्मरिष्यन्ति। बहुवचनम् इति शब्दः अस्ति किल, इदं बहुवचनकार्यं वदति, न बहुवचनं वदति। वस्तुतः बहुवचनशब्दः सामान्ये नपुंसकं, बहुवाचकाः, बहुत्ववाचकाः इत्यर्थे, बहुत्ववाचकाः इत्यर्थः। तत्र एकस्मिन् जात्याख्ये विशेषे जातिरूपे वस्तुनि तत्र बहुत्वबोधकः शब्दः वर्तते। बहुत्वबोधकः शब्दः सामान्ये नपुंसकं बहुवचनः इति वक्तुं शक्यते। तत्र नन्दिग्रही उपचादिभ्यः के उच्यते किल, ल्युः प्रत्ययः वचनः इति भवति। तत्र जात्याख्यायां बहुत्ववाचकः अयं शब्दः। एकस्मिन् एकमेव वस्तु तत्र उच्यते, बहु वस्तु नोच्यते अत्र, परन्तु बहुत्ववाचकशब्दः तत्र वर्तते। बहुत्ववाचकशब्दः किमर्थं कथं सङ्गच्छते इति चेत् व्यक्तिद्वारा सङ्गच्छते, अवयवद्वारा सङ्गच्छते कथञ्चित्। यतः अक्षीणि मे प्रदर्शनीयानि इत्यत्र व्यक्तिद्वारापि बहुत्वं न भवति, पादामे सुकुमारः इत्यत्रापि न भवति। परन्तु अत्र कः क्लेशः, पादाः मे किमस्ति, अक्षीणि मे इत्यत्र उभयत्रापि क्लेशः नास्ति। सुकुमाराः प्रदर्शनीयाः इत्यत्र कथं बहुवचनम् आगतम् इति चेत् विशेष्य निघ्नत्वात्
विशेष्य यल्लिङ्गं भवति तद्रीत्या तद् आगतमस्ति तत्रापि समन्वयः अवयवद्वारा वा व्यक्तिद्वारा वा कथञ्चित् यतः बहुत्वं कुत्रचित् व्यक्तिद्वारा अन्वेति प्रकृते नान्वेति कुत्र अन्वेति इति चेत् जनता तत्र अस्ति किल एकवचनं जात्येकवचनं तत्र बहुत्र वर्तते जात्येकवचनं जनो ब्रवीति लोकस्तु भुवने जने लोकः एवं ब्रवीति इति लोकः ब्रवीति लोकः एकः नास्ति किल बहवः मिलित्वा किल वदन्ति अतः लोक तादृशस्थले तु व्यक्तिद्वारा बहुत्वान्वयस्तु भवितुम् अर्हति इति स्थितिः सम्पन्नो व्रीहिरित्यत्र व्रीहित्वे एकत्वम् अस्ति तत्र जात्याख्यः वक्तुं शक्यते न अस्माकं तु शक्यते वैयाकरणानां विरोधः नास्ति शक्यते सम्पन्नो व्रीहिरित्यत्र शक्यते अतः इतः परं तत्र भाष्यकारेण पक्षान्तरम् उक्तमस्ति अयं नियमः सामान्यापेक्षः इदानीं पुनः श्लोकं प्रति गच्छामः संख्या चैव तथा तिङां प्रसिद्धो नियमस्तत्र नियमप्रकृतेषु वा इत्यस्ति प्रसिद्धो नियमः इति पर्यन्तं सामान्यापेक्षनियमः इति भाष्यकारः वदति सामान्यापेक्षनियमः नाम सजातीयनिषेधमात्रं न क्रियते अन्यसामान्यं अन्यत् सर्वमपि निषेधति नियमः इति भाष्यकारस्य अभिप्रायः तत्र भाष्यवचनमस्ति आचार्यप्रवृत्तिः ज्ञापयति अव्ययादपि सुपः स्वादयः भवन्ति यदेशः ब्रवीति अव्ययादात् सुप यदेशः अव्ययादात् सुपः इति लुगं शास्ति इति अनेन किं ज्ञायते अव्ययादात् सुपः इति आचार्येण पाणिनिना उक्तत्वात् अत्र अव्ययादपि स्वादयः भवन्ति इत्युक्तमस्ति प्रकृते कथम् उपयोगः इति चेत् अयं नियमः सामान्यापेक्षः नियमः सामान्यापेक्षः नियमः नाम तत्र विभक्त्यन्तरार्थस्यैव व्यावृत्तिः इति न कस्यापि तत्र सर्वस्यापि अर्थस्य व्यावृत्तिः अर्थशब्देन शक्यार्थः विवक्षितः प्रसिद्धो नियमः इत्यत्र प्रसिद्धः नियमः शक्तिनियमः प्रसिद्धः इति शब्दस्य सत्वात् निरूढलक्षणा नियमः निरूढलक्षणायाः विवरणमपि अत्र ग्रन्थकारेण भट्टवार्तिके उक्तमिति अत्र ग्रन्थकारेण उक्तमस्ति प्रसिद्धमेव तत् किमिति चेत् यत्र तावत् अर्थस्मरणं शक्तिसम्बन्धादिकं विना शक्तिसम्बन्धादिज्ञानं विना भवति तत्र निरूढलक्षणा न झटिति उपस्थितिः यत्र अर्थस्य भवति सोऽर्थः निरूढलक्ष्य अतएव शक्तितुल्या लक्षणा निरूढलक्षणा इत्युच्यते तदत्रापि आनीतमस्ति इदं कथं लभ्यते चेत् प्रसिद्धपदेन लब्धं प्रसिद्धो नियमः नियमप्रकृतेषु इदानीम् अनेन किम् उच्यते इति चेत् किं भवता उक्तं तत्र विषयत्वे लक्षणा न सम्भवति विषयत्वे साम्प्रतिकलक्षणा उच्यते मया निरूढलक्षणापि नोच्यते शक्तिरपि नोच्यते किम् अत्र कोऽयं नियमः अन्यस्मिन् अर्थे शक्तिर्वा निरूढलक्षणा वा न भवति साम्प्रतिकलक्षणा तु भवितुम् अर्हति साम्प्रतिकलक्षणा समयः तत्र साम्प्रतिकलक्षणा तु भवितुम् अर्हति इदानीं पश्यन्तु पूर्वोक्तस्थले तत्र कर्तृकर्मणोः कृति इत्यत्र निरूढलक्षण एव उच्यते साम्प्रतिकलक्षणा नोच्यते अनुशातं तदर्थमेव वर्तते छन्दसि सुपां सुपो भवन्ति इत्यत्र
प्रतिप्रसवः कथम् आगतः प्रतिप्रसवः कथम् आगतः इत्यत्र निरूढलक्षणा स्वीक्रियते इति निरूढलक्षणा स्वीक्रियते तत्रापि प्रतिप्रसवः भवितुमर्हति। इदानीं प्रश्नः आचार्यप्रवृत्तिर्ज्ञापयति इति भाष्यमस्ति, किमर्थम् इदम् उक्तवान्? साम्प्रतिकलक्षणे एव वक्तुं शक्यते अव्ययादात् सुपः इति इदं ज्ञापकम् इत्युक्तवान्। सुपः विधानेन ज्ञापकेन अयं नियमः लब्धः। तत्र किञ्चित् स्पष्टं मया नोक्तमस्ति पूर्वं। तत्र किं भवति, अव्ययादात् सुपः इति सूत्रकारः सूत्रितवान्, तेन किं ज्ञाप्यते इति भाष्यकारः वदति चेत् सामान्यापेक्षः अयं नियमः, नाम कोऽपि अन्यः अर्थः न भवति। विभक्तेः सजातीयः अन्यः विभक्त्यर्थः न भवति इति एतावन्मात्रं न, विभक्त्यर्थ स्वार्थभिन्नः अर्थः कोऽपि न भवति, न भवति इति लभ्यते। अयं विषयः कथं ज्ञातः इति चेत् अव्ययादात् सुपः इति सूत्रकरणेन ज्ञायते। तत्र इदं सूत्रं कथम् अमुम् अर्थं ज्ञापयति, इति चेत् यदि यः कोऽपि अर्थः लक्षणया लभ्येत तर्हि सूत्रं किमर्थं सः तत्र करोति? लक्षणया अर्थे लभ्ये किमर्थं सूत्रं सः कृतवान्? तेन इदं ज्ञायते इत्युक्तम्। अत्र प्रश्नः इदानीं क्रियते, साम्प्रतिकलक्षणा न दुष्टा इति भवता उक्तं किल, तर्हि ज्ञापयति इति किमर्थम्? इदं सूत्रं ज्ञापकमिति कथम् उच्यते? साम्प्रतिकलक्षणया एव लभ्यते किल, अव्ययात् सुपः भवन्ति इति। लुग्विधानार्थं सुपः तत्र भवन्ति, लुग्विधानेनैव सुपः भवन्ति इति ज्ञायते। लुग्विधानेन तदेव वदामि, लुग्विधानेनैव सुपः तत्र भवन्ति इति ज्ञायते। सत्यं, तर्हि लुग्विधानार्थं तु आवश्यकमेव किल सूत्रं, व्यर्थं कथं भवति? तदेव लुग्विधानार्थं तत्र लक्षणया एव अयम् अर्थः लभ्यते किल। कः अर्थः लभ्यते? सुप् प्रत्ययः उत्पन्नः भवति किल लक्षणेन। पश्यन्तु, भावेपि सुपः भवन्ति इत्यर्थः आगच्छति। लुक् तु कथं सिद्ध्यति? अन्येन सूत्रेण न सिद्ध्यति किल। तदेव ज्ञापकं। तत्र ज्ञापकं किं भवति? चारितार्थ्यमस्ति किल, इति संशयो जायते। समीचीनं। लुग्विधानं ज्ञापकम् इत्युच्यते। लुग्विधानं ज्ञापकं, लुकं शास्ति इति किल उक्तमस्ति। तत्र लक्षणया एव, साम्प्रतिकलक्षणया अयम् अर्थः लभ्यते चेत् लुग्विधानेन इदं ज्ञाप्यते इति किमर्थं वक्तव्यं? लुग्विधानेन अयं नियमः अस्ति इति कथं ज्ञापनीयं? तत्र पश्यन्तु, साम्प्रतिकलक्षणया अयम् अर्थः यदि लभ्यते, तर्हि लुकः विधानं किमर्थम् इति सः पृच्छति। तस्य अर्थः मया एवं गृहीतः अस्ति। अव्ययादात् सुपः इति सूत्रमस्ति। तत्र अव्ययाद् उपरि सुपो भवन्ति, लुक् भवति। सूत्रस्य न भव, क्रमं वदामि अहम्। अव्ययात् सुपः भवन्ति, लुकं तत्र अनुशास्ति आचार्यः। सामान्यापेक्षः अयं नियमः बहुषु बहुवचनं, द्वेकयोर्द्विवचनैकवचने इत्यस्ति। तत्र वस्तुतः संख्या अव्ययस्थले संख्या न विवक्षिता। तत्र सुप्रत्ययः भवति।
सुप्रत्ययः भवति चेत् तस्य कश्चन अर्थः भवति, एकत्वं वा एकत्वम् अर्थः भवति। अयम् अर्थः साम्प्रतिकलक्षणया लभ्यते चेत् किमर्थं तत्र लुक् विधानं तत्र कृतम् इति। तत्र मध्ये एतेषां प्रश्नः अस्ति। लुग् विधानेन सुपः आक्षेपः वर्तते। किमर्थम् आक्षेपः? लक्षण परन्तु मम तत्र संशयः इदानीमेव जायते, साम्प्रतिकलक्षणाया उपपत्तौ इति पृच्छति। साम्प्रतिकलक्षणा कस्मिन् अर्थे? साम्प्रतिकलक्षणया उपपत्तौ इति प्रश्नः कृतः भाटरस्य। सुपाम् अपेक्षा नास्ति चेत् प्रश्नः साम्प्रतिकलक्षणा इति पदमस्ति किल। साम्प्रतिकलक्षणा कस्मिन् अर्थे? साम्प्रतिकलक्षणा कस्मिन् अर्थे इति तद् वक्तव्यं। साम्प्रतिकलक्षणा कस्मिन् अर्थे इति तु वक्तव्यं। साम्प्रतिकलक्षणा एकत्वादौ इति किल वक्तव्यम्। एकत्वादौ वक्तव्यम्। एकत्वादौ अस्ति इति स्वीकृत्य उच्यते। एकत्वादौ साम्प्रतिकलक्षणा सुपः लुप्ताया अथवा लुगं प्राप्नुतः भविष्यति इति एवं स्वीकुर्मः। सुविभक्तिः तत्र भवति। सुविभक्तिः भवति चेदेव लुक् भवति। लुकः अनुशासनं सूत्रकारेण कृतमस्ति। इदानीम् एतेन अनुशासनेन ज्ञाप्यते, किं ज्ञाप्यते? सामान्यापेक्षः नियमः इति। समीचीनम्। अत्र कः साम्प्रतिकलक्षणा कस्मिन् अर्थे इत्युक्तौ अव्ययम् अस्ति किल। अव्ययादुपरि यद्यपि संख्या न विवक्षितः, यदि कदाचित् विवक्षिता इति मन्यते, एकत्वं सामान्यतः एकत्वम् अर्थः, सामान्यतः एकत्वम् अर्थः, तस्य एकत्वम् अर्थः साम्प्रतिकलक्षणया लभ्यते चेत् लुक् विधानेन लब्धम्। एकत्वम् अर्थः सामान्यतः लभ्यते चेत् लुक् विधानेन ज्ञापकेन अत्र सामान्यापेक्षः नियमः इति कथं लभ्यते इति पृष्टम्। सुपां प्राप्तिः न, सुपां प्राप्तिः ज्ञाप्यते। समीचीनं। तथा नास्ति भो। साम्प्रतिकलक्षणया एव उपपत्तौ साम्प्रतिकलक्षण एवं भवतु, परन्तु लुग् विधानेन ज्ञायते। अत्र एवं स्यात् इति मन्ये, यः कोऽपि विभक्तिविशेषात् अत्र भवतु। समीचीनं। यः कोऽपि विभक्तिविशेषः भवतु, तस्याः विभक्तेः एकत्वम् अर्थः भवतु इति प्रश्ने आचार्यः लुकम् अनुशास्ति। तेन किं ज्ञायते? तत्र प्रथमैकवचनमेव भवति इति ज्ञायते। यदि प्रातिपदिक पदत्वसिद्ध्यर्थं वदामि, नापेक्षते, पदत्वसिद्ध्यर्थं या कापि विभक्तिः भवितुमर्हति, तस्याः विभक्तेः इदमेकत्वम् अर्थः जस् भवति इति मन्यताम्। जस् भवति, शस् भवति इति मन्यताम्। तस्याः विभक्तेः इदम् एकत्वम् अर्थः इति स्यात्, तर्हि अयं सूत्रकारः अव्ययादात् सुपः इति सुपः लुकम् अनुशिष्टवान्। तेन किं ज्ञायते? तत्र प्रथमैकवचनमेव भवति, तस्यैव लुक् भवति इति ज्ञायते। अन्या विभक्तिः नास्ति इति ज्ञायते। इदानीम् अत्र प्रश्नः कः? अनन्तरं वदामि। इदानीं विषयः आगतः। तदनन्तरम् अयं प्रश्नः भवति, किमर्थम् इदम् एवं सूत्रितवान् अयम् इति चेत् तत्र ज्ञापकम् अस्ति सामान्यापेक्षः अयं नियमः। विभक्तेः अन्यस्मिन् अर्थे लक्षणा वा कापि नास्ति इति नियमः इति आचार्यः अत्र ज्ञापयति।
ज्ञापयति। अनेन ज्ञापनेन किं ज्ञातम्? अनेन ज्ञापने अयं नियमः अस्ति इति ज्ञापितम्। इदानीं प्रश्नः क्रियते साम्प्रतिकलक्षणः यदि न दोषः एवं ज्ञापनकथनम् अयुक्तं। न दोषः, काचित् विभक्तिः तत्र भवितुमर्हति, साम्प्रतिकलक्षणा भवितुमर्हति इति प्रश्नः मया तु गृहीतमस्ति। भवता उच्यते प्रथमाधिक्रमे मानाभावादिति, सोऽपि कश्चन पक्षः अस्ति। तत्र समाधानम् उच्यते सत्यं, परन्तु साम्प्रतिकलक्षण ज्ञापकत्वं कुतः ग्रन्थकारेण उक्तम् इति चेत् लोकवेदसाधारण्येन इदं वक्तव्यम्, अथवा साम्प्रतिकलक्षणायाः अस्वीकारपक्षे। साम्प्रतिकलक्षणायाः अस्वीकारेऽपि साम्प्रतिकलक्षणायाः स्वीकारे दोषः नास्त्येव। साम्प्रतिकलक्षणायाः स्वीकारे किं कर्तव्यम् इति तदानीम् अनुशासनमेव अपेक्षितम् इत्यभिप्रायः। अन्ते काचन कोटिः वर्तते। अन्ते तैरुच्यते तर्हि यदि साम्प्रतिकलक्षणा न दोषाय भवति तर्हि छन्दसि सुपां सुपो भवन्ति इति प्रतिप्रसवः कथम्? तत्रापि छान्दस दक्षिणायाः धुरि दक्षिणायाः इत्यत्र साम्प्रतिकलक्षणा स्वीक्रियताम् इति चेत् तत्र तु प्रतिप्रसवः अपेक्षितः। कुतः इति चेत् काश्चिन्नैव अप्रयोगतः इत्यस्ति। काश्चित् नैव अप्रयोगतः भट्टवार्तिके वर्तते। तत्र अत एव रूपवस्त्रम् इति प्रयोगः नास्ति। रूपशब्दस्य रूपिणी लक्षणा न स्वीक्रियते। रूपवस्त्रं नीलवस्त्रम् इतिवत् रूपवस्त्रम् इति प्रयोगः नास्ति। काश्चित् नैव अप्रयोगतः। एवञ्च अत्र अयं निषेधः लोके वर्तते। तस्य निषेधस्य प्रतिप्रसवः अयं। धुरि दक्षिणायाः इत्यत्र लक्षणः तावत् नैवाप्रयोगतः। गङ्गायां घोषः इतिवत् प्रसिद्धमिदं नास्ति, अतः प्रतिप्रसवः कृतः। अन्ते यतैः उच्यते ज्ञाततास्वीकारपक्षे क्रियाजन्यफलशालित्वमेव आगच्छति, अतः कोऽपि दोषः नास्ति इति समादधते। वैयाकरणपक्षम् आश्रित्यापि अत्र किञ्चित् समाधानम् उक्तं। एवं कर्मत्वविशेषः भवति। तत्र वैयाकरणमतानुसारेणापि उक्तमस्ति चैत्रः स्वं पश्यति इत्यत्र। अधेयत्वादिकं तत्तु नैयायिकमते किल। भो समयः नास्ति। कथं लभ्यते चेत् तत्र व्युत्पत्तिवादे उक्तमस्ति कर्मणि द्वितीया इति अनुशासनस्य कर्मणि आधेयत्वान्वित स्वार्थबोधक तथा वदामि। द्वितीया आधेयत्वार्थिक स्वसौभिव्याहृत पदान्तरा बोध्य आधेयत्वान्वित स्वार्थान्वित आधेयत्वान्वित स्वार्थबोधक बोधकत्वात् एवम् इति तत्र व्याख्याने उक्तमस्ति। अतः तत्र चैत्रः स्वं पश्यति इत्यत्र वैयाकरणमतमेव आश्रितमस्ति। तत्र वैयाकरणे एवम् उक्तमस्ति आकडाराद् एका संज्ञा इति प्रथमाध्यायस्य चतुर्थपादे वर्तते। कडारः कर्मधारे इति पर्यन्तं वर्तते। अत्र चैत्रः स्वं पश्यति इत्यत्र संज्ञाद्वयं न भवति इति उक्ते आचार्येण खण्डनं कृतं। खण्डदेवाचार्येण तथा वक्तुं न शक्यते। स्वम् इति वर्तते, अतः भेदः कथं वक्तुं शक्यते इति चेत् तथा नास्ति। तत्र चैत्रः स्वं पश्यति इत्यत्र शरीरविशिष्टः आत्मा, तत्र चैत्रपदार्थः स्वपदार्थः मनोवच्छिन्नः आत्मा, मनोवच्छिन्नः आत्मा चैत्रपदार्थः इति भेदे उक्तं स्वम् इति शब्दः अनन्वितः स्यात्। अनन्तरं चैत्रः चैत्रं पश्यति इति प्रयोगः न, चैत्रः चैत्रं गच्छति पश्यति इति प्रयोगः न स्यात्।
अयं चैत्रः अन्यः अन्यः चैत्रः अन्यः यदि आत्ममात्रं विवक्ष्यते इत्यादिकं तत्र उक्तमस्ति। एतैस्तु किम् उक्तमस्ति, क्रियाजन्यफलशालित्व समनीयतः कश्चन अखण्डधर्मः चैत्रः स्वं पश्यति इत्यत्रापि कोऽपि दोषः नास्ति। मनोवच्छिन्नः आत्मा तत्र चैत्रशब्देन स्वीक्रियते, शरीरावच्छिन्नः आत्मा तत्र स्वशब्देन स्वीक्रियते, तथा स्वीकर्तुं शक्यते। उक्तञ्च भाष्ये महाभाष्ये बुद्ध्या भेदं परिकल्प्य इत्यादि शब्दः वर्तते। बुद्ध्या भेदपरिकल्पनं कृत्वा द्वौ आत्मानौ भवतः, द्वौ आत्मानौ इति प्रयोगः वर्तते। तत्र द्वौ आत्मानौ भवतः इति भाष्यकारेण उक्तम्, अतः अत्र दोषः नास्ति इति कथितमस्ति। अहम् एतावत् उक्त्वा महान् समयस्य रक्षणीयः। धन्यवादः। संक्षिप्ते काले एव निर्दिष्टे काले एव